ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। ॐ विघ्नेश्वराय नमः। ॐ वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कमन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ स्थिरस्ताणुप्रभुर्भीमप्रवरो वरदो वर सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भव जडी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावना हरश्च हरणाक्षश्च सर्वभूतहरप्रभु प्रवृत्तिश्च निवृत्तिश्च नियतश्शाश्वतो ध्रुव श्मशानवासी भगवान् खजरो गोचरोर्दना अभिवाद्यो महाकर्मा तपस्वी भूतभावना उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापति महारूपो महाकायो वृषरूपो महायश महात्मा सर्वभूतात्मा विश्वरूपो महाहनु लोकपालो अन्तर्हितात्मा प्रसादो हयगर्दभि पवित्रं च महाश्चैव नियमो नियमाश्रिता सर्वकर्मा स्वयंभूत आदिरादिकरो निधि सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधक चन्द्रसूर्यशनिकेतुर्ग्रहो गृहपदुर्वर अद्रत्र्या नमस्कर्ता मृगबाणार्पणो नख महातपा घोरतपा दीनो दीनसाधक संवत्सरकरो मन्त्रप्रमाणं परमं तप योगी योज्यो महाबीजो महारेता महाबल सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहन दशबाहुस्त अनिमिषो नीलकण्ठ उमापति विश्वरूपः स्वयं श्रेष्ठो बलवीरो अबलोगण गणकर्ता गणपतिर्ग्वासो कामएव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हर कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशनी शतघ्नी खड्गी पट्टिशी चायुधी महान् स्रुवहस्तस्वरूपश्च तेजस्तेजस्करो निधि उष्णीषी च स्वक्त्रश्च उदग्रो विनदस्तथा दीर्घश्च हरिकेशश्च सुदीर्थकृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्कर अजश्च बहुरूपश्च गन्धधारी कबर्द्यभि ऊर्ध्वरेदा ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थल त्रिजडी चीरवासश्च रुद्रसेनापतिर्विभु अहश्चरो नक्तञ्जरस्तिग्नमन्यु सुवर्चसा गजः दैत्यः कालो लोकधाता गुणाकर सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृता कालयोगी महानादः सर्वकामचतुष्पथ निशाचरप्रेतचारी भूतचारी महेश्वर बहुभूतो बहुधर स्वर्भानुरमितो गति नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसा घोरो महातपापाशो नित्यो गिरिहो नभा सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रिदा अधर्षणो धर्षणात्मा यज्ञः कामनाशक दक्षयागापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलहामुदितो अर्धो अजितो अवर गम्भीरघोषो गम्भीरो गम्भीरबलवाहन निग्रोधरूपो निग्रोधो वृक्षकर्णस्थितिर्विभु सुतीक्ष्णदशनश्चैव महाकायो महानन। विश्वक्सेनो हरिर्यज्ञः संयुगापीठवाहन तीक्ष्णस्थापश्वहर्यस्य सहायकर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुख हुदाशनसहायश्च प्रशान्तात्मा हुदाशना। उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी मुण्डी जडी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताळी घली कालकडङ्गडा नक्षत्रविग्रहमदुर्गुणबुद्धिर्लयोगम प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुख विमोचनः सुसरणो हिरण्यकवचोद्भव मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतुर्यनिनादीजः सर्वतोद्यपरिग्रह व्याळरूपो गुहावासी गुहो माली तरङ्गवित्। त्रिजशस्त्रिकालदृक् कर्म सर्वबन्धविमोचनः बन्धनस्थसुरेन्द्राणां युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासा वासवो अमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमाम्। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो अमुख्यश्च देहश्च काहली सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपादीहवशखगः रौद्ररूपोऽंशुरादित्यो बहिरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचर सर्ववासी श्रियावासी उपदेशकरोकर मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदा पक्षीज पक्षरूपश्च अतिदीप्तो विशाम्पदि उन्मादो मदनकामो हेष्योद्धोऽर्थकरो यश वामदेवश्च वामश्च प्राग्दक्षिणश्च वामन सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधका भिक्षुश्च भिक्षुरूपश्च विपणो मृद्रव्यय महासेनो विशाखश्च षष्ठिभागो गवम्पदि वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचना वाजस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरकालो निशाचारी पिनागवान् निमित्तस्थो निमिस्तच्च नन्दर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दीज नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गचारुलिङ्गस्तथैव च लिङ्गाध्यक्षसुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अध्यात्मानिगतो बल इतिहासः सकलश्च गौतमोत्थनिशागरा। दम्भो हृदम्भो वैदम्भो वश्यो वशकरः कलि लोककर्ता पशुपति महाकर्ता ह्यनौषध अक्षरं परमं ब्रह्म बलवश्चक्र एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गदागदा बहुप्रसादः सुस्वप्नो दर्पणो धत्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दन महामेघनिवासी च महाघोरो वशीकर अग्निज्वालो महाज्वालो ह्यदिद्धूम्रो हुतो हवि वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्त्वदाङ्गलुब्धश्च शोभनो निरवग्रह स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघु उल्सङ्गश्च महाङ्गश्च महागर्भपरायण कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशा महामूर्धा महामात्रो महानेत्रो निशालय महान्दगो महाकर्णो महोष्ठश्च महाहनु महानासो महाकम्बु महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्द्रात्मा मृगालय लम्बनो लम्बितोष्ठश्च महामायपयोनिधि महादन्दो महादंष्ट्रो महाजिह्वो महामुख महानखो महारोमा महाकेशो महाजड प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिः साधनः स्नेहनो अस्नेहश्चैव अजितश्च महामुनि वृक्षागारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षसामास्य हृत् सहस्रामिते क्षण। यजुपादभुजो गुह्यप्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शना।